ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां प्रातिपदिकार्थः इव प्रथमायाः अभ्यर्थः। प्रातिपदिकं तात्पर्यग्राहकमेव। तत्र प्रातिपदिकार्थस्य प्रत्ययार्थे प्रथमार्थे अन्वयः इति नोच्यते, यतोहि अभेदसम्बन्धः वर्तते इति कृत्वा। अतः तत् तात्पर्यग्राहकमेव भवति इत्येवम् उक्त्वा, यत्र क्रियापदं न श्रूयते अस्ति इत्यादिपदम् अध्याहृत्य अन्वयः उच्यते। नीलघटस्थले तु तत्र पार्ष्ठिकः एव अन्वयः, अभेदबोधः मानसः एव इति। तत्र शाब्दबोधे तु नीलस्य घटेन सह अन्वयः नोच्यते, किन्तु मानसः एव इत्येवम् अंशः पूर्वं निरूपितः। अनन्तरमिदानीम् अरुण एकहायन्योः अभेदभानप्रकारः। नीलघटयोः अभेदः मानसबोधे विषयः भवति इत्येवं निरूपितं। तर्हि अरुणया पिङ्गाक्ष्य इत्यादिष्वपि स्थलेषु अभेदबोधः कथं भवति इत्यादि निरूपणीयं भवति। तदत्र उच्यते। निरूपणीयं नाम तत् पूर्वोक्तैरित्येव वक्तव्यं, मानसबोधविषयत्वं वक्तव्यं। तथा सति तथा युज्यते वा न वा इत्यादि प्रश्नः। न च शब्दात् अभासमानस्य भेदस्य वेदोत्थज्ञानविषयत्वाभावात् अरुणयैकहायन्या इत्यत्र आरुण्यस्य एकहायन्याम् अन्वय अकरणेऽपि दोषाभावापत्तिः। किमुच्यते? नीलो घटः इत्यादिषु स्थलेषु यथा प्रतिपादितं तथैव अरुणया एकहायन्या इत्यत्रापि प्रतिपादनं कर्तव्यं। नाम अरुणया इत्यत्र गुणः करणत्वे अन्वयति, तादृशकरणत्वं निरूपकतासम्बन्धेन त्रयभावनायाम् अन्वयति। एकहायन्यादिष्वपि तथा तत्र प्रातिपदिकार्थः तृतीयोपात्ते करणत्वे अन्वयति। तद् यत् करणत्वं तद् करयभावनायां निरूपकतासम्बन्धेन नाम स्वरनिरूपक उद्देश्यकत्वसम्बन्धेन अन्वयति, करणत्वम् अन्वयति इत्येवं वक्तव्यमस्ति। इत्येवमस्ति स्थितिः। तर्हि तत्र आरुण्यस्य नाम अरुणरूपवतः अस्य च एकहायन्याश्च यः सम्बन्धः अभेदसम्बन्धः, सः कथं तत्र उपपादनीयः? अभेदबोधस्तु भवति, भेदानुभवः वर्तते। तद् कथमिति चेत् नीलो घटः इत्यत्र यथा पूर्वं निरूपितं मानसबोधविषयत्वमादाय तदुपपादनीयम् इत्येवं। नीलो घटः इत्यस्मिन् स्थले अभेदबोधः मानसः इति यथा उक्तं, तद्वत् अत्रापि अभेदबोधः मानसः इत्येवं। परस्परं तत्र अन्वयः आरुण्यं तत्र एकहायन्याम् अन्वितं प्रतीयते। आरुण्यविशिष्ट एकहायनीति मानसबोधे गृह्यते इति वक्तव्यं। तर्हि अयं यः अभेदः आरुण्यरूपविशिष्टस्य एकहायन्याश्च यः अभेदः, सः मानसबोधविषयः चेदपि वेदोत्थज्ञानविषयो नास्ति। वेदोत्थज्ञानं नाम वेदवाक्यजन्यशाब्दबोधीय विषयः नास्ति इति कृत्वा वेदवाक्यजन्यशाब्दबोधीयविषयत्वं यदि न भवति अरुणया एकहायन्या, तर्हि आरुण्यम् एकहायन्याम् अन्वयं न प्राप्नोति चेदपि श्रमः नास्ति। तत्र आरुण्यस्य करणत्वम् एकहायन्याः करणत्वम् इत्येतावन्मात्रं वेदवाक्यजन्यबोधे विषयः। आरुण्यस्य एकहायन्याश्च यः सम्बन्धः अथवा आरुण्यरूपविशिष्टस्य एकहायन्याश्च यः सम्बन्धः, सः सम्बन्धः अभेदरूपसम्बन्धः, सः वेदोत्थज्ञानविषयो नास्ति इति कृत्वा सः तथा नाङ्गीक्रियते चेदपि श्रमः न स्यात्, एकहायन्याम् अन्वय अकरणेऽपि। आरुण्यस्य एकहायन्यम् अन्वयः न सम्पाद्यते चेदपि दोषाभावापत्तिः, दोषो न स्यात्। वस्तुतः आरुण्यस्य एकहायन्याम् अन्वयः यदि न स्वीक्रियते दोषः। अयं सिद्धान्ते तथा अरुणाधिकरणे तथा उच्यते। वासःप्रभृतिषु आरण्यस्य निवेशो नास्ति, गवि एव तत्र आरुण्यस्य निवेशः इत्येवं सिद्धान्तः वर्तते मीमांसकानां। तदिदानीं न स्यात्।
इत्येवं। यतो हि सः मानसबोधविषयः मानसबोधविषयः वेदोत्थज्ञानविषयो नास्ति इत्येवम्। अतः दोषः न स्यात् इत्येवम् आपत्तिः। तत्र उत्तरमुच्यते वेदापेक्षित अर्थविषयकस्य मानसस्यापि ज्ञानस्य वेदतात्पर्यविषयतः वेदोत्थत्वात् ಅಂದ್ರೆ वेद अपेक्षित अर्थविषयकस्य मानसस्यापि ज्ञानस्य वेदे अपेक्षितः यः अर्थः वेदवाक्यजन्य शाब्दबोधानुरोधेन अपेक्षितः यः अर्थः तादृश अर्थविषयकं यत्किञ्चित् ज्ञानं तद् मानसज्ञानं वा भवतु अर्थापत्तिज्ञानं वा भवतु अन्यादृशं वा भवतु अनुमित्यात्मकं वा भवतु तस्य सर्वस्यापि ज्ञानस्य मानसस्यापि नाम मानसं वा भवतु अर्थापत्ति सम्बन्धि वा भवतु अथवा अनुमित्यात्मकं वा भवतु तस्य सर्वस्यापि ज्ञानस्य वेदतात्पर्यविषयकत्वं स्वीक्रियते वेदतात्पर्यविषयकत्वम् इत्येव स्वीक्रियते इति अतः वेदोत्थत्वम् इति वक्तुं शक्यते तानि सर्वाण्यपि ज्ञानानि वेदोत्थानि ज्ञानानि इत्येव वक्तुं शक्यन्ते इत्येवम् अतः प्रकृते कथं वक्तव्यम् इति चेत् तत्र आरुण्यस्य तत्र एतद् द्रव्यापेक्षा वर्तते एकहायन्यादीनां च गुणापेक्षा अस्ति अतः वेद अपेक्षित अर्थविषयकमेव ज्ञानमिदं वेदापेक्षित अर्थविषयकमेव मानसज्ञानम् अभेदविषयकं मानसं ज्ञानं वेदापेक्षित अर्थविषयकमेव अस्ति इति कृत्वा तदीयविषयस्य अभेदस्य वेदतात्पर्यविषयत्वम् इत्येवं वक्तुं शक्यते इत्येवम् अतः अनुपपत्तिर्न वर्तते अयम् अभेदबोधः वेदोत्थः एव अस्ति अतः अनुपपत्तिर्नास्ति आरुण्यस्य एकहायन्यामेव अन्वयः वासः प्रभृतिषु आरुण्यस्य अन्वयः नास्ति एकहायन्यम् अन्वयः भवत्येव इत्येवम् न हि वेदपदवृत्तिविषयत्वं वेदजन्यशाब्दबोधविषयत्वमेव वा वेदतात्पर्यविषयत्वप्रयोजकम् यथात्वे इत्यादि अग्रे वेदपदवृत्तिविषयत्वं वेदघटकीभूतं यत् पदं तादृशपदस्य या वृत्तिः शक्तिर्वा लक्षणा वा गौणी वा तादृशवृत्तिविषयत्वं वृत्तिप्रतिपाद्यः यः अर्थः सः वेद तात्पर्यविषयत्वप्रयोजको भवति इति न किमर्थं वेदपदवृत्तिविषयत्वमित्येतावन्मात्रम् यद्युच्यते तर्हि धर्मः विषयो न स्यात् यतोहि धर्मः तत्र संसर्गादिकमपि भवति इष्टनिरूपितसाधनत्वं विधिबोधित इष्टसाधनत्वम् इति वक्तव्यं तर्हि तत्र विधिबोधितत्वं इष्टसाधनत्वे तत्र अनुमित्यादिकं प्रविष्टं भवति अनन्तरम् इष्टनिरूपितं साधनत्वम् इत्यादि बहु किञ्चित् तत्र विधिसम्बन्धः बोधितत्वं त्यक्त्वा विधिसम्बन्धः इति स्वीक्रियते चेत् पुनः तत्रापि सम्बन्धः संसर्गः इत्येवम् उक्त्वा तत्र संसर्गादिकमपि प्रविष्टं वर्तते इति कृत्वा अयं भवति वाक्यार्थः तर्हि तत्र पदवृत्तिविषयत्वं न वर्तते इति कृत्वा धर्मस्यापि किं स्यात् वेदतात्पर्यविषयत्वं न स्यात् अतः द्वितीयः पक्षः उक्तः वेदजन्यशाब्दबोधविषयत्वमेव वा तत्र प्रथमस्थले वृत्तिविषयत्वं पदार्थेषु एव वर्तते संसर्गेषु नास्ति इत्येवम् अतः द्वितीयमुक्तं शाब्दबोधविषयत्वं पदार्थेष्वपि वर्तते संसर्गेष्वपि वर्तते अतः धर्मस्य तात्पर्यविषयत्वं वेदतात्पर्यविषयत्वं सिद्ध्यति वेदजन्यशाब्दबोधविषयत्वम् इत्यदि उच्यते संसर्गादिसाधारण्येन इदं वर्तते इति कृत्वा धर्मस्यापि वेदतात्पर्यविषयत्वं सिद्ध्यति अतः इदमेव भवतु वेदजन्यशाब्दबोधविषयत्वमेव वेदतात्पर्यविषयत्वप्रयोजकं भवतु इति चेत् तदपि न वेदपदवृत्तिविषयत्वम् अपि वेदतात्पर्यविषयत्वप्रयोजकं न भवति वेदजन्यशाब्दबोधविषयत्वमपि वेदतात्पर्यविषयत्वप्रयोजकं न भवति किमर्थम् इति चेत् उभयत्र दोषः उच्यते अथवा अन्तिमेव यतोहि इदं तु पूर्वमेव निरस्तम् अन्तिमेव इत्यपि स्वीकर्तुं शक्यते तथात्वे
इमाम् अगृभ्णन् रशनामृतस्य इत्यश्वाभिधानीमादत्ते इत्यत्र शाब्दबोधे मन्त्र अश्वाभिधानी सम्बन्धमात्रस्यैव विषयीकरणात् तस्य च लिङ्गकल्प्यश्रुत्यैव सिद्धौ एतद्वाक्यवैयर्थ्यापत्तेः। इमाम् अगृभ्णन् रशनामृतस्य इत्यश्वाभिधानीमादत्ते इति विधिवाक्यम् अत्र चयनप्रकरणे इदं वर्तते। इमामगृभ्णन् रशनामृतस्य इति मन्त्रः तस्य पादः अत्र प्रथमः पादः अत्र गृहीतः। इमामगृभ्णन् रशनामृतस्य इत्यस्य मन्त्रस्य अमृतस्य इति पर्यन्तं प्रथमः पादः मन्त्रस्य प्रतीकार्थम् आद्यप्रतीकः अत्र गृहीतः इति शब्देन सम्पूर्णः मन्त्रः ग्राह्यः। किञ्च इति शब्देन करणत्वेनापि मन्त्रः अश्वाभिधान्यङ्गत्वेन अश्वाभिधानि आदानाङ्गत्वेनापि विधीयते इत्येवमस्ति स्थितिः। तत्र अश्वः अपि वर्तते गर्दभः अपि वर्तते। उभयोः अपि बन्धनं कर्तव्यमिति कृत्वा उभयसम्बन्धिनी रज्जुः अपि वर्तते। अश्वाभिधानि अभिधानी नाम रज्जुः, अभिदधाति नाम बन्धनं करोति इत्येवं, यया सा अभिधानी रज्जुः इत्यर्थः। तर्हि सा या अभिधानी द्वयं वर्तते। अश्वस्य अभिधानी गर्दभस्य अभिधानी इत्येवम्। अश्वाभिधानी मादत्ते इत्येवम् अश्वाभिधान्याः आदाने अयं मन्त्रः विनियोक्तव्यः इत्येवं भवति सामान्यतः। तदेव अत्र उक्तम् इत्यत्र शाब्दबोधे मन्त्र अश्वाभिधानी सम्बन्धमात्रस्यैव विषयीकरणात् यतोहि तत्र इमामगृभ्णन् रशनामृतस्य इति मन्त्रेण अश्वाभिधान्याः आदानं कर्तव्यम्। अतः तत्र मन्त्रः अश्वाभिधानी आदानम् अनयोः सम्बन्धः। अश्वाभिधानी सम्बन्धो नाम अश्वाभिधान्याः आदानरूपसम्बन्धः तन्मात्रमत्र विषयीक्रियते। मात्रशब्देन किं वार्यते इति चेत् गर्दभ अभिधानि सम्बन्धभावः अत्र न विषयः। मन्त्रस्य अश्वाभिधानी आदानस्य अश्वाभिधानी सम्बन्धः एव अत्र शाब्दबोधे विषयः। गर्दभाभिधानी या वर्तते, गर्दभ अभिधान्या सह मन्त्रस्य सम्बन्धो नास्ति इत्यंशः अत्र शाब्दबोधे न विषयः। मात्रशब्देन तद्वार्यते। एतावन्मात्रं विषयः, अन्यः कश्चन विषयः तत्र नास्ति इति विषयीकरणात् तस्य च नाम मन्त्रस्य अश्वाभिधानी सम्बन्धस्य च मन्त्रस्य अश्वाभिधान्या सह यः सम्बन्धः सः तस्य सम्बन्धस्य लिङ्गकल्प्यश्रुत्यैव सिद्धौ एतद्वाक्यवैयर्थ्यापत्तेः। अयं यः अंशः सः लिङ्गेनैव अस्माभिर्ज्ञातुं शक्यते। तदर्थं च एतस्य विधेरपेक्षा नास्ति। कथं लिङ्गेन कल्पयितुं शक्यते इति चेत् इमामगर्भणं रशनामृतस्य इति मन्त्रः इमां रशनां ऋतस्य रशनाम् अगृभ्णन् नाम गृहीतवन्तः इत्यर्थः। अगृह्णन् इत्यर्थः नाम गृहीतवन्तः। अगृह्णन् इति वक्तव्ये अगृभ्णन् इति वेदे भवति। तर्हि इमां रशनाम् अगृभ्णन् ऋतस्य रशनाम् इमां रशनाम् अगृभ्णन् गृहीतवन्तः अगृह्णन् इत्येवम्। तर्हि अत्र लिङ्गात् मन्त्रलिङ्गात् सामर्थ्यात् रशनां देवताः गृहीतवन्तः। इमां रशनाम् अगृभ्णन् देवताः इमां रशनाम् अगृभ्णन् इत्येवं। तर्हि देवताः गृहीतवन्तश्चेत् सामान्यतः ग्रहणमत्र मन्त्रेण प्रकाश्यते। तर्हि अयं मन्त्रः ग्रहणे विनियोक्तव्यः इत्येवम् अस्माभिर्ज्ञायते। अतः इमां रशनाम् अगृभ्णन् इत्यनेन रशनाग्रहणे अयं मन्त्रः प्रयोक्तव्यः इति लिङ्गेन ज्ञायते। लिङ्गञ्च सामर्थ्यं तादृशसामर्थ्यकल्प्यश्रुत्या रशनाग्रहणे अयं मन्त्रः प्रयोक्तव्यः इत्येवं यदि सिद्ध्यति तर्हि मन्त्र अश्वाभिधानी ग्रहणे अयं मन्त्रः प्रयोक्तव्यः इति सिद्ध्यत्येव। अभिधानी नाम रशना एक एव। रशना नाम रज्जुः, अभिधानी नामापि रज्जुः एव अस्ति। तर्हि रशनाम् अगृभ्णन् इत्यनेन रशनाग्रहणे नाम अभिधानी ग्रहणे अयं मन्त्रः प्रयोक्तव्यः इति अर्थः सिद्ध्यति।
लिङ्गकल्प्यश्रुत्यैव अयमर्थः सिद्ध्यति तर्हि पुनः एतस्य वाक्यस्य व्यर्थता स्यात्। इमामगर्भं रशनामृतस्य इत्यश्वाभिधानिमादत्ते इति पुनः किमर्थं विधिवाक्यस्यापेक्षा? लिङ्गेनैव ज्ञातुं शक्यते चेत् पुनः विधेः निरूपणं किमर्थं क्रियते इति व्यर्थता स्यादस्य वाक्यस्य। इदं वैयर्थ्यं कथं परिह्रियते इति चेत् तत्परिहारार्थम् अनुमीयमानस्य लैङ्गिकश्रुत्यभावस्यापि वेदतात्पर्यविषयत्व अनापत्तेः परिसंख्याफलकत्व अनापत्तिः। एतादृशवैयर्थ्यपरिहारः मीमांसकैः कथं क्रियते इति चेत् अनुमीयमानः यः लैङ्गिकश्रुत्यभावः तत्र लिङ्गेन श्रुतिर्न कल्प्यते इत्यनुमीयते। यस्मात् लिङ्गेन दुर्बलेनैव प्रमाणेन अयमंशः सिद्ध्यति सत्यं, परन्तु दुर्बलेन प्रमाणेन अंशः सिद्ध्यति चेत् गर्दभरशनायामप्ययं मन्त्रः प्रयुज्येत। यतोहि लिङ्गं कल्पयति चेत् रशनाग्रहणे अयं मन्त्रः इति लिङ्गं श्रुतिं कल्पयेत्। इमामगर्भरशनामृतस्य इति मन्त्रेण रशनां गृह्णीयात् इत्येवं कश्चन विधिः, काचन श्रुतिः उन्नीयते लिङ्गेन। तर्हि रशनां गृह्णीयात् इत्यनेन गर्दभरशनायामपि अयं मन्त्रः प्रयुज्येत। तत्तु अत्र तु विधौ तावत् अश्वाभिधानमित्युक्तं, तस्मात् यावत् अतः विध्यनुरोधेन चिन्तयामश्चेत् तत्र गर्दभरशनदाने मन्त्रः नापेक्षते इति। अतः किं स्वीक्रियते? लिङ्गस्य विषयः अन्यादृशः अस्ति। रशनासामान्यग्रहणे अयं मन्त्रः इति लिङ्गेन ज्ञायते, अश्वरशनाग्रहणे अयं मन्त्रः इति तु विधिना ज्ञायते। तस्मादेवं स्वीक्रियते। तत्र लिङ्गेन यावता श्रुतिः प्रकल्प्यते ततः पूर्वमेव अनया श्रुत्या इमामगर्भणं रशनामित्यादि श्रुत्या तत्र कश्चन अर्थः निश्चितः वर्तते इति कृत्वा लिङ्गं श्रुतिं नैव कल्पयितुं प्रभवति पूर्वमेव श्रुतेः क्लिप्तत्वात् इत्येवम्। अतः लिङ्गकल्प्यश्रुतेरभावः लैङ्गिकश्रुत्यभावः अनुमीयते। अत्र लिङ्गेन श्रुतिर्न कल्पनीया इत्येवम् अनुमीयते। अस्तु दुर्बले अत्र विधिना बुध्यमानः अंशः दुर्बलेनैव ज्ञातुं शक्यते, तर्हि पुनः विधेः का अपेक्षा? अपूर्वत्व रक्षणं कर्तव्यं सर्वत्र। अत्र इदानीम् अयम् अंशः गृहीतः एव अस्ति, अगृहीतबोधकत्वम् अपेक्षते। अगृहीतार्थग्राहकत्वं विधेरपेक्षते। अत्र गृहीतार्थग्राहकत्वमेव भवति किल, यतोहि लिङ्गेनैव अयमंशः ज्ञातुं शक्यते। भवद्भिर्यद्यपि लिङ्गेन श्रुतिः न कल्प्यते इत्याद्युच्यते, परन्तु तत् ज्ञातुं शक्यते आसीत् किल इति चेत् अतः अपूर्वत्वरक्षणार्थं पुनः परिसङ्ख्या इत्येवम् उन्नीयते। तत्र गर्दभरशन्याम् अयं मन्त्रः न प्रयोक्तव्यः इत्येवं स्वीकृत्य अत्र विचारः क्रियते। तदेव तत्र परिसङ्ख्याफलकत्वं स्वीक्रियते, इदं न स्यात्। तत्परिहारार्थं लैङ्गिकश्रुत्यभावः अनुमीयते, तदनुसारेण परिसङ्ख्या सिद्ध्यति। अतः तादृशपरिसङ्ख्याफलकत्वं न स्यात्। किमर्थम्? अनुमीयमानं यद् अनुमीयमानः लैङ्गिकश्रुत्यभावः वेदतात्पर्यविषयः न जातः एतावता। अतः वेदतात्पर्यविषयत्व अनापत्तेः परिसङ्ख्याफलकत्वं न स्यात्। अयम् अनुमितिविषयः जातः। लैङ्गिकश्रुत्यभावः कीदृशः? वेदोत्थज्ञानविषयो न, शाब्दबोधविषयो न। पूर्वमिदुक्तं वेदजन्यशाब्दबोधविषयत्वमेव यदि वेदतात्पर्यविषयत्वप्रयोजकं भवति, लैङ्गिकश्रुत्यभावः अनुमीयमानः सः वेदतात्पर्यविषयत्वप्रयोजको न भवति। वेदतात्पर्यविषयत्वप्रयोजको न भवति चेत् परिसङ्ख्याफलकत्वादिकमपि तत्र न स्यात्। अस्य विधेः पुनः व्यर्थता स्थिरा एव स्यात्। इदं सर्वं व्यर्थतापरिहारार्थं कल्प्यते। तत्परिहारार्थम् इत्यनेन व्यर्थतापरिहारार्थं यत् कल्पनमासीत् तत्सर्वं वेदजन्यशाब्दबोधविषयः न भवति इति कृत्वा वेदतात्पर्यविषयः अपि न भवति। तस्मात् एतत् सर्वं
नस्य परिहारकल्पनं यद् अस्ति तत् किमपि तत्र उपपादयितुं न शक्यते इत्यापत्तिः। अतः किं वक्तव्यं, वेदपदवृत्तिविषयत्वं वा वेदजन्यशाब्दबोधविषयत्वं वा वेदतात्पर्यविषयत्वप्रयोजकं नैव भवति। तर्हि किं वेदतात्पर्यविषयत्वप्रयोजकं किम् इति चेदुच्यते। अतः एतादृशदोषसद्भावात् पूर्वोक्तेषु पक्षेषु एतादृशदोषस्य सद्भावात् वेद अपेक्षा शामक ज्ञानविषयत्वमेव वेदतात्पर्यविषयत्वप्रयोजकम्। वेदस्य काचन अपेक्षा भवति, आकाङ्क्षा भवति। तादृश आकाङ्क्षा अपेक्षा शामकज्ञानविषयत्वम्, आकाङ्क्षा शामकं यज्ञानं तद्विषयत्वम्, तदेव वेदतात्पर्यविषयत्वप्रयोजकम् इति स्वीक्रियते। तच्च गुणविशिष्टद्रव्यस्य एकहायन्यादेश्च अभेदेपि अक्षतमेव। इदानीम् अत्र सर्वत्र दोषो वार्यते। वेद अपेक्षा शामकज्ञानविषयत्वम्, इमामगृभ्रन् रशनामृतस्य त्यश्वाभेदानि मादत्ते इति विधिः वेदः। तदीय अपेक्षा वर्तते लिङ्गेनैव सिद्धौ, पुनः अत्र किमर्थम् अयं विधिः इत्येवम् अपेक्षा अस्ति। तदपेक्षा शामकं ज्ञानं भवति लैङ्गिकश्रुत्यभावः। तन्मूलकतया गर्दभरशन्यां मन्त्रस्य अनुच्चारणं गर्दभरशन् परिसङ्ख्या इत्येव। वेदस्य काचन अपेक्षा अस्ति दुर्बलेनैव सिद्धौ। किमर्थमत्र विधिना एवं निरूप्यते, अगृहीतार्थबोधकत्वभङ्गः अपि तत्र भवति किल इत्येवं जिज्ञासा अस्ति। तादृशजिज्ञासा शामकं ज्ञानं भवति लैङ्गिकश्रुत्यभावः अनुमितिः। तन्मूलकतया परिसङ्ख्या उन्नयनम् इति सर्वं वेदापेक्ष शामक ज्ञानं भवति। तद्विषयं किं किं भवति, तद्विषयः कः कः इति चेत् लैङ्गिकश्रुत्यभावः परिसङ्ख्या इत्येतत् सर्वं वेदापेक्षा शामकज्ञानविषयः। अतः तत्र वेदतात्पर्यविषयत्वं वर्तते एव। लैङ्गिकश्रुत्यभावस्य वेदतात्पर्यविषयत्वमस्ति, परिसङ्ख्यायाश्च वेदतात्पर्यविषयत्वमस्ति इत्येवम् उक्त्वा तत्र एतत् सर्वं परिहारार्थं यत् कल्प्यते तत् सर्वं वेदतात्पर्यविषयीभूतमेव भवति इति वक्तुं शक्यते। अन्यथा इमामगृभ्रन् इत्यस्य व्यर्थता एव स्यात्, दुर्बलेनैव सिद्धम् इति। तर्हि तुल्ययुक्त्या अरुणया एकहायन्या इत्यत्रापि एवं रीत्या वारणं कर्तुं शक्यते। अरुणया एकहायन्या इत्यस्मिन् स्थले आरुण्यस्य परिच्छेद्य द्रव्यापेक्षा वर्तते, एकहायन्यादीनां च परिच्छेदकगुणापेक्षा वर्तते। अतः वेद अपेक्षा शामकं ज्ञानं भवति अभेदविषयक मानसज्ञानं। तादृशमानसज्ञानस्य मानसज्ञानविषयीभूतस्य अभेदस्य अभेदः अभेदो वा भवतु आरुण्यसमवायि समवायिनी एकहायिनी इति वा भवतु यत्किञ्चित्, तस्यापि वेदतात्पर्यविषयत्वं वक्तुं शक्यते इत्येवं। तच्च गुणविशिष्टद्रव्यस्य एकहायन्यादेश्च अभेदेपि अक्षतमेव। तच्च एतादृशवेदापेक्षशामकज्ञानविषयत्वम्। अपेक्षा कीदृशी इति निरूपितं। तत् शामकं ज्ञानं भवति अरुणगुणविशिष्ट एकहायिनी इत्येवं मानसबोधः। तादृशबोधविषयत्वम् अभेदे वर्तते इति कृत्वा अभेदेपि एतादृशवेदापेक्षशामकज्ञानविषयत्व रूपं यद् वेदतात्पर्यविषयत्वप्रयोजकं तदस्ति इति कृत्वा अभेदस्य विवक्षा वर्तते एव। अतः आरुण्यस्य एकहायन्यामेव सम्बन्धः वासः प्रभृतिषु सम्बन्धो नास्ति इत्यंशः अत्र उन्नेतुं शक्यते। सिद्धान्तः रक्षितः भवति इत्येवम् अंशः अत्र दृष्टः। व्याख्यानं न चेति अयमर्थः। नीलोघटः इत्यादौ अभेदानुभवः मानसः न तु शाब्दः इत्यङ्गीकारे अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति इत्यत्रापि एकहायन्याम् आरुण्यविशिष्टद्रव्य अभेदस्य शब्दात् अभासमानतया वेदजन्यज्ञान अविषयत्वात् एकहायन्यां तस्य अनन्वयेऽपि क्षत्यभावात् गुणान्तरविशिष्टायाः अप्येकहायन्याः क्रयणसाधनतापत्तिः इति।
इत्येवं दोषः। अयमर्थः इत्यनेन न च इत्यत्र शङ्कायाः उपपादनं कृतं। नीलो घटः इत्यादौ अभेदानुभवः मानसः न तु शाब्दः इत्यङ्गीकृतं पूर्वम्। शाब्दबोधे अभेदो न भासते, अपि तु तत्र तत्रैव मानसबोधे एव अभेदः भासते इति स्वीकृतं। तर्हि तुल्यया युक्त्या अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति इत्यत्रापि तथैव वक्तव्यम्। अरुणया अरुण इति रूपविशेषः, पिङ्गाक्षी इत्यत्र पिङ्ग इति इत्यपि रूपविशेषः अस्ति। तादृशम् अक्षः चक्षुः यस्याः इति पिङ्गाक्षी। एकं संवत्सरम् एकः संवत्सरः यस्याः वर्तते, एकं हायनं यस्याः एकहायनी इत्येवं तया सोमं क्रीणाति इति। अत्र एतेषां त्रयाणामपि अरुणया पिङ्गाक्षि एकहायिनी इति त्रिभिः पदैः बुद्धाः ये अर्थाः, तेषां त्रयाणामपि अभेदः बुध्यते मानसबोधवेलायां। तत् को बुध्यते? मानसबोध बोधे बुध्यते अभेदः, अत्र शाब्दबोधे तु न बुध्यते। तद् इत्यत्रापि एकहायन्याम् आरुण्यविशिष्टद्रव्याभेदस्य शब्दादभासमानतया अयमभेदः शब्दान्न भासते, नीलो घट इति वदेव वक्तव्यम्। अतः मानसबोधे सः विषयः इति कृत्वा वेदजन्यज्ञान अविषयत्वात् वेदजन्यज्ञाने अभेदः न विषयः। अतः एकहायन्यां तस्य अनन्वयेपि एकहायिनी पदार्थे आरुण्यस्य सम्बन्धः न स्वीक्रियते चेदपि क्षत्यभावात् दोषो नास्ति। यतोहि वेदवाक्यजन्यज्ञाने सः विषयो वा न विषयः। तर्हि अस्माभिः यथा कथञ्चिदपि अनुष्ठानं कर्तुं शक्यते, वेदेन तथा स्पष्टतया नोक्तम् इति कृत्वा गुणान्तरविशिष्टायाः अप्येकहायन्याः क्रयणसाधनतापत्तिः। आरुण्यं भवतु, अहं गुणान्तरमपि स्वीकरोमि, यतोहि आरुण्यस्य इदानीम् एकहायन्यमन्वयः वेदवाक्यजन्यशाब्दबोधेन विषयः, वेदेन तथा नोक्तमस्ति। वेदेन तथा यस्मात् नोक्तं तस्मात् मया रूपान्तरविशिष्टमपि गृहीतुं शक्यते इत्येवम् आपत्तिरस्ति मानसबोधविषयत्वाङ्गीकारे। अभेदस्य मानसत्वाङ्गीकारादाः शब्दादभासमानस्येति। शब्दात् तस्य भानं नास्ति, दोषाभावापत्तिरिति। अरुणावाक्ये आरुण्यस्य एकहायन्याश्च प्रथमतः क्रयणभावनायामन्वयेऽपि पाश्चात्यबोधे आरुण्य अभेदस्य एकहायन्यां भानात् तद्गुणविशिष्टायाः एव क्रयणसाधनत्वम् अभीष्टं सिद्ध्यति। कदा अभीष्टं सिद्ध्यति इति चेत् अरुणावाक्ये आरुण्यस्य एकहायन्याश्च प्रथमतः क्रयणभावनायामन्वयेऽपि, प्रथमतः उभयोः आरुण्यस्य एकहायन्याश्च क्रयणभावनायामन्वयः भवति कारकत्वात्, कारकाणां परस्परमन्वयो नास्ति, अतः क्रयणभावनायामन्वयः स्वीक्रियते। पाश्चात्यबोधे आरुण्याभेदस्य एकहायन्यां भानात् आरुण्य अभेदः, आरुण्याभेदो नाम आरुण्यविशिष्टद्रव्य अभेदः एकहायन्यां भासते, तद्गुणविशिष्टायाः एव क्रयणसाधनत्वम् अभीष्टं सिद्ध्यति। तद्गुण तादृश आरुण्यरूपगुणविशिष्टस्य एव तत्र क्रयणसाधनत्वम्, गुणविशिष्टायाः एव एकहायन्याः क्रयणं प्रति साधनत्वम् इति अभीष्टः अंशः सिद्ध्यति। परन्तु अभेदस्य मानसत्वे तु इदानीं पाश्चात्यबोधे अभेदः विषयः इत्यपि न, मानसबोधे इति। सः पाश्चात्यबोधः वैधः एव बोधो भवति, मानसबोधस्तु न वैधः, विधिसम्बन्धो नास्ति। पाश्चात्यबोधे विधिर्भासते, मानसबोधे विधिर्न भासते। अतः पाश्चात्यबोधे यद्यभेदः विषयः तर्हि सः विधिविषयो भविष्यति, मानसबोधे यदि विधि अभेदः विषयः तर्हि सः विधिविषयो न भवति। अतः अभेदस्य मानसत्वे तु यदि युष्माभिः पाश्चात्यबोधो नाम अत्र वैधः बोधः विवक्षितः, मानसत्वे अङ्गीक्रियमाणे तु तथा न भवति, वैधत्वं नायाति। अतः निरुक्तरीत्या तस्य एकहायन्याम् अनन्वयेऽपि दोषो नास्ति, वेदोक्तार्थ अनुल्लङ्घनात्। वैधे विधि विधिसम्बन्धि बोधे, वैधे बोधे अभेदः न विषयः, विधिना अभेदः न विषयीकृतः अस्ति। तस्मात् मया अन्यद्रूपविशिष्टाम् मया अन्यद्रूपविशिष्टया एकहायन्यापि यदि
गोः क्रयणं क्रियते तर्हि वेदोक्त अर्थस्य उल्लङ्घनं कृतम् इति तु न भवति। अतः वेदोक्तार्थ अनुल्लङ्घनात् गुणान्तरविशिष्टानाः अपि क्रयणकरणत्वापत्तिः इति तात्पर्यम् इति दोषः। क्रयणकरणत्वं स्यात्। अयं कश्चन वस्तुतः अयं दोषः एव तन्न स्यात् इदानीं तद्भवता उपपादयितुं न शक्यते। नाम एतत् स्वीक्रियते चेदपि दोषो न स्यात्। वस्तुतः तद् दोषः इष्यते परन्तु दोषो न स्यात् इत्येव इति तात्पर्यम्। समाधत्ते वेदापेक्षते इति अयमर्थः। वेद अपेक्षित अर्थविषयकस्य मानसस्यापि ज्ञानस्य वेदतात्पर्यविषयत्वमस्ति इति तादृशमानसज्ञानविषयस्य आरुण्यभेदस्यापि वेदार्थत्वमस्ति। वेद अपेक्षा शामकज्ञानविषयत्वं वेदापेक्षित अर्थविषयकस्य मानसस्यापि ज्ञानस्य वेदतात्पर्यविषयतया इत्येव उक्तम्। वेद अपेक्षित अर्थविषयकं यत्किञ्चित् ज्ञानं मानसज्ञानं वा अनुमित्यात्मकं वा अर्थापत्यात्मकं वा भवतु तथात्मा तस्य ज्ञानस्य वेदतात्पर्यविषयकत्वम् अस्ति इति वेदतात्पर्यविषयकत्वम् अस्ति इत्येवं स्वीक्रियते। अतः तादृशमानसज्ञानविषयस्य आरुण्याभेदस्य आरुण्याभेदो नाम आरुण्यगुणविशिष्टद्रव्य अभेदस्य वेदार्थत्वमस्ति इत्यपि वक्तुं शक्यते अनुपपत्तिर्नास्ति। अतः एकहायन्याम् आरुण्यस्य अन्वयः एव इति तदकरणे दोषः। तर्हि अयम् अभेदः वेदतात्पर्यविषयीभूतः एव जातः इदानीम्। अभेद यद्यपि सः वैधे बोधे न विषयः वैधे बोधे अभेदः न विषयः मानसबोधे विषयः चेदपि सस्य वेद अपेक्षा शामकज्ञानविषयत्वमस्ति इति कृत्वा वेदतात्पर्यविषयत्वं तु अभेदस्य अस्ति एव। अतः वेदतात्पर्यविषयीभूतस्य अभेदस्य अकरणे तत्र दोषः भवत्येव इत्यर्थम्। अतः एकहायन्याम् आरुण्यस्य अन्वयः एवेति तदकरणे रूपान्तरविशिष्ट गौः यदि स्वीक्रियेत तर्हि दोषः एव इति। न हि यः वेदघटकपदवृत्तिविषयः वेदजन्यशाब्दबोधविषयो वा स एव वेदतात्पर्यविषयः इति नियमोऽस्ति। एवं नियमः नास्ति। वेदघटकीभूतं यत् पदं वेदपदवृत्तिविषयत्वं वेदजन्यशाब्दबोधविषयत्वं वा इति मूले अस्ति तस्य व्याख्यानरूपम्। वेदघटकीभूतं यत् पदं तस्य पदस्य वृत्तिः शक्तिलक्षणगौण्यादि तद्वृत्तिविषयत्वं वा वेदजन्यशाब्दबोधविषयत्वं वा विषयत्वं प्रयोजकमित्यादि वक्तुम् इति एवं नियमः नास्ति। तर्हि किं किन्तु वेद अपेक्षितः यः अर्थः स एव वेदतात्पर्यविषयः। वेदापेक्षितः अर्थः स एव तात्पर्यविषयः इति स्वीक्रियते। सः पदवृत्तिविषयो वा भवतु शाब्दबोधविषयो वा भवतु मानस अनुभवविषयो वा अस्तु न तत्र नैर्भर्यं किमपि इत्येवम् अभिप्रायः। यत्र क्वचन सः विषयो भवतु परन्तु वेद अपेक्षितः अस्ति चेत् सः वेदतात्पर्यविषयीभूतः इति स्वीक्रियते। तदा मानसस्यापि ज्ञानस्य इत्यादिना वेदतात्पर्यविषयत्वप्रयोजकत्वम् इत्यन्तेन ग्रन्थेन एतावत्पर्यन्तम् अयम् अंशः निरूपितः। संसर्गलभ्यार्थ अभिप्रायेणाः वेदजन्यशाब्दबोधे इति प्रथमः पक्षः आसीत् वेदपदवृत्तिविषयत्वमिति। तत् त्यक्त्वा वेदजन्यशाब्दबोधविषयत्वपर्यन्तं किमर्थम् अनुधावनं क्रियते चेत् वेदपदवृत्तिविषयत्वमित्युच्यते चेत् संसर्गस्य ग्रहणं न स्यात् धर्मस्य वेदतात्पर्यविषयत्वं न स्यात्। अतः वेदजन्यशाब्दबोधविषयत्वमित्येवम् उच्यते। विपक्षे बाधकमाः तथात्वे यद्येवं स्वीक्रियते तर्हि अन्यत्र दोषः। तथा नियमस्वीकारे तथा नियमो नाम वेदजन्यशाब्दबोधविषयत्वमेव वेदतात्पर्यविषयत्वप्रयोजकम् इति यदि स्वीक्रियते चेत् इमामगृह्णन् इति अगृह्णन् अगृह्णन् इत्येवम् अर्थः। अगृह्णन् अगृह्णन् हृग्रहोर्भश्छन्दसि हः इत्यनेन गृहधातोः हकारस्य भकार छन्दसि हकारस्य स्थाने भकारो भवति इत्येवम्। ह्रीधातोः ग्रहधातोश्च एवं भवति। अभिधानि इति शब्दस्य कः अर्थः इति चेत् अभिधीयते बध्यते अनया इत्यभिधानि
करणे ल्युट् बन्धनसाधनं रज्ज्वादि तत्र बुध्यते इत्येवम्। अयमर्थः। यदि तथा नियमः क्रियते तदा इमाम् अग्रभन् रशनामृतस्येत्यश्वाभिधानीमादत्ते इति मन्त्रविनियोगविधेः परिसङ्ख्याफलकत्वनापत्तिः। इमामग्रभन् इत्यत्र न इत्यत्र इति मास्तु वेदपदवृत्तिविषयत्वं वा वेदजन्यशाब्दबोधविषयत्वं वा वेदतात्पर्यविषयत्वप्रयोजकमिति नियमः क्रियते चेत् तदा इमाम् अग्रभन् रशनामृतस्येत्यश्वाभिधानीमादत्ते इत्यस्मिन् स्थले मन्त्रविनियोगविधिर्यः वर्तते तस्य परिसङ्ख्याफलकत्वं न स्यात्। तथा हि अनेन मन्त्रेण अश्वरशनाग्रहणे इमामग्रभन् इति मन्त्रः अङ्गम् इति बोध्यते। अनेन मन्त्रेण नाम अश्वरशनाग्रहणे इमामगर्भन् इति मन्त्रः अङ्गमिति बोध्यते। तत्र अर्थप्रकाशनसामर्थ्यरूपात् अनेन मन्त्रेण इत्यपेक्षे अनेन विधिना इति युज्यते। तथैव युक्तमिति चिन्तयामि अनेन विधिना इति मूले द्रष्टव्यमेकवारम्। अङ्गमिति बोध्यते। तत्र अर्थप्रकाशनसामर्थ्यरूपात् लिङ्गात् अर्थप्रकाशनसामर्थ्यरूपात् लिङ्गात् रशनासामान्यग्रहणे अङ्गत्वेन प्राप्तः अयं मन्त्रः रशनाग्रहणत्वसामान्यात् अश्वरशनाग्रहणेऽप्यङ्गत्वेन प्राप्तः इति लिङ्गेन तत् कल्प्यश्रुत्या वा मन्त्रस्य अश्वरशनाङ्गत्वे सिद्धे तद्बोधकं विनियोजकवाक्यं व्यर्थम् इत्याशङ्कायां लिङ्गकल्प्यश्रुत्या हि गर्दभरशनाग्रहणे अश्वरशनाग्रहणे च उभयत्र इमामगर्भन् इति मन्त्रसम्बन्धः अवगम्येत। अनया प्रत्यक्षया विनियोजकश्रुत्या तु अश्वरशनाग्रहणे एव मन्त्रसम्बन्धः बोध्यते। तेन गर्दभरशनारूपशेषणः निवृत्तिः फलम्। एवञ्च प्रत्यक्षश्रुतिबलात् लिङ्गकल्पनीयश्रुत्यभावः अनुमीयते इत्येवं सामान्यतः स्थितिरस्ति। महान् विषयः सञ्जातः। व्याख्यानम् एवं पूर्वम् उक्तः एव अंशः तावतापि अनेन विधिना इमामगर्भन् रशनामृतस्येत्यश्वाभिधानीमादत्ते इति यः मन्त्रविनियोगविधिः अनेन विधिना अश्वरशनाग्रहणे इमामगर्भन् इति मन्त्रः अङ्गमिति बोध्यते इति तु दृष्टम्। अश्वाभिधानीम् इति वर्तते। अतः इमाम् अगृह्णन् इति मन्त्रः अश्वरशनाग्रहणे प्रयोक्तव्यः इत्यंशः अस्मात् विधेः अवगम्यते। परन्तु तत्र अर्थप्रकाशनरूपसामर्थ्यमपि वर्तते। इमाम् अगृह्णन् रशनामिति सामर्थ्यरूपात् लिङ्गात् लिङ्गमपि लिङ्गरूपप्रमाणेन रशनासामान्यग्रहणे अङ्गत्वेन अयं मन्त्रः प्राप्तः। सामर्थ्यानुरोधेन चिन्तनं क्रियते चेत् रशनासामान्ये अयं मन्त्रः प्रयोक्तव्यः इति तु ज्ञायते। यतोहि तत्र मन्त्रे अश्वाः इत्यादि न श्रूयते। इमा रशनाम् अगृह्णन् इत्येव श्रूयते। अतः रशनासामान्ये अयं मन्त्रः प्रयोक्तव्यः इति। अतः रशनाग्रहणत्वसामान्यात् अश्वरशनाग्रहणेऽप्यङ्गत्वेन प्राप्तः। रशनाग्रहणे यदि मन्त्रः प्रयोक्तव्यः तर्हि अश्वरशनाग्रहणेऽप्ययं मन्त्रः प्रयोक्तव्यः एव इत्येवम् अस्ति इति लिङ्गेन तत् कल्प्य श्रुत्या वा तर्हि विधिना बोध्यमानः अंशः लिङ्गेनैव ज्ञातुं शक्यते। तर्हि रशनाग्रहणे प्रयोक्तव्यश्चेत् अश्वरशनाग्रहणेऽपि प्रयोक्तव्यः। तर्हि श्रुत्या बुध्यमानः अर्थः लिङ्गेन प्राप्तः इत्येवं द्योत्यते। परन्तु लिङ्गेन तत्कल्प्य श्रुत्या वा मन्त्रस्य अश्वरशनाङ्गत्वे सिद्धे प्रमाणान्तरेणैव अयमंशः सिद्ध्यति चेत् तद्बोधकं विनियोजकवाक्यं व्यर्थम्। अगृहीतार्थबोधकत्वम् अपेक्षते। अत्र तु प्रमाणान्तरेण गृहीतार्थबोधकमेव भवति। इदम् अयं विधि बोधकः एव भवति इति किल व्यर्थता स्यात् किल इत्येवं जिज्ञासायाम् आशङ्कायां लिङ्गकल्प्यश्रुत्या हि गर्दभरशनाग्रहणे अश्वरशनाग्रहणे च उभयत्र इमामगर्भन् इति मन्त्रसम्बन्धः अवगम्येत। अनया प्रत्यक्षया विनियोजकश्रुत्या तु अश्वरशनाग्रहणे एव मन्त्रसम्बन्धः बोध्यते इति वैलक्षण्यमस्ति। यदि लिङ्गेन श्रुतिः कल्प्यते सामर्थ्येन श्रुतिः इति उच्यते तर्हि अयम् अंशः लभ्यते सत्यं, परन्तु इतोपि अधिकः अंशोऽपि लभ्यते।
गर्दभरशनाग्रहणे अश्वरशनाग्रहणे च उभयत्र इमामगृभ्रन् इति मन्त्रसम्बन्धः अवगम्येत लिङ्गकल्पश्रुत्या। सामर्थ्यम् उभयसाधारणमस्ति। अनया प्रत्यक्षया विनियोजकश्रुत्या तु यदि विधानम् अङ्गीक्रियते तर्हि अश्वरशनाग्रहणे एव मन्त्रसम्बन्धः बोध्यते। तु हि अत्र अश्वाभिधानी इति वर्तते, तर्हि अश्वरशनाग्रहणे एव अयं मन्त्रः इत्येवं निश्चयः भवति। लिङ्गं बोधयति चेत् लिङ्गेन कल्प्य श्रुत्या यदि बोध्यते चेत् रशनासामान्यग्रहणे अयं मन्त्रः, अनेन विधिना तु अश्वरशनाग्रहणे अयं मन्त्रः इत्येवं विषयवैलक्षण्यं वर्तते इति। तदनुरोधेन तेन गर्दभरशनारूपशेषिणः निवृत्तिः फलं यद्यपि अयमंशः प्राप्तः, परन्तु तत्र व्यापकरूपेण प्राप्तः, अत्र विधिना व्याप्यरूपेण प्राप्तः अस्ति इति कृत्वा तदतिरिक्तस्थले अयं मन्त्रः न प्रयोक्तव्यः इति शेषिनिवृत्तिः अत्र फलमिति स्वीक्रियते। गर्दभरशना भवति शेषि, कस्य दृष्ट्या? लिङ्गकल्प्यश्रुतिदृष्ट्या गर्दभरशनाग्रहणमपि शेषि वर्तते, तस्य निवृत्तिः भवति इत्येवम्। एवञ्च प्रत्यक्षश्रुतिबलात् लिङ्गकल्पनीयश्रुत्यभावः अनुमीयते। प्रत्यक्षतः यस्मात् श्रुतिरस्ति तस्मात् लिङ्गेन श्रुतिर्न कल्पनीया इत्येवम् अनुमीयते। लिङ्गकल्प्यश्रुतिः भवति चेत् कीदृशी भवति? लिङ्गकल्प्या श्रुतिश्च इमामगर्भणन् इति मन्त्रेण रशनां गृह्णीयादित्येवं श्रुतिः भवति। तादृशश्रुत्यभावात् गर्दभरशनाय मन्त्रसम्बन्धो नास्ति इति पर्यवत्। एतादृशी श्रुतिर्नैव कल्प्यते, तथा उन्नीतमस्ति इदानीं विधेः सार्थक्यार्थं, तथा श्रुतिर्न कल्प्यते। न कल्प्यते चेत् गर्दभरशनाय मन्त्रसम्बन्धः नास्ति इति पर्यवस्यति। एवञ्च अनुमीयमानस्य श्रुत्यभावस्य वेदतात्पर्यविषयत्वाभावे परिसङ्ख्याफलकत्वं विनियोजकवाक्यस्य न सिद्धे। विनियोजकवाक्यम् अगृभ्रन् रशनामृतस्य त्वश्वाभिधानी मादत्ते इति विनियोजकं वाक्यं, तस्य वाक्यस्य परिसङ्ख्याफलकत्वेन सार्थक्यं वक्तव्यं, तदिदानीं न सिद्ध्यति। किमर्थम्? श्रुत्यभावः अनुमीयते, अनुमीयमानस्य श्रुत्यभावस्य वेदतात्पर्यविषयत्वं न स्यात्। वेदतात्पर्यविषयत्वम् इति नास्ति, परिसङ्ख्यापर्यन्तम् अनुधावनमपि तत्र न भवति इत्येवं। पुनः अस्य व्यर्थता एव स्यादिति। एवञ्च अनुमीयमानस्य श्रुत्यभावस्य वेदतात्पर्यविषयत्वाभावे परिसङ्ख्याफलकत्वं विनियोजकवाक्यस्य न सिद्ध्यति। अतः वेदपदवृत्त्यविषयस्यापि वेदजन्यशाब्दबोध अविषयस्यापि अनुमीयमानस्य वा मानसविषयस्य वा वेदतात्पर्यविषयत्वं वेद अपेक्षा शामकज्ञानविषयत्वमेव अङ्गीक्रियते इति। वेदपदवृत्तिविषयत्वं न भवति चेदपि चलति, वेदजन्यशाब्दबोधे सः विषयः न भवति चेदपि चलति। अनुमितश्चेत् अनुमीयमानस्य मानसविषयस्य वा, सः अनुमितिविषयो वा भवतु, मानसबोधे विषयो वा भवतु, अर्थापत्तिविषयो वा भवतु, तस्य वेदतात्पर्यविषयत्वं स्वीक्रियते। कदा? वेदापेक्षशामकज्ञानविषयत्वम् अस्ति चेत् एवम्, अतः तदङ्गीक्रियते इति। एकहायन्याम् आरुण्यविशिष्टद्रव्याभेदस्यापि परिच्छेद्यपरिच्छेदकाकाङ्क्षा शामकज्ञानविषयत्वात् वेदतात्पर्यविषयत्वमस्ति एव इति सिद्धम् इति। एकहायन्याम् आरुण्यविशिष्टद्रव्येण सह यः अभेदः सोऽपि वेदतात्पर्यविषयीभूतः एव वर्तते। कथं? परिच्छेद्यपरिच्छेदकाकाङ्क्षा शामकज्ञानविषयत्वम् अस्ति। आरुण्यस्य परिच्छेद्याकाङ्क्षा, एकहायन्याः परिच्छेदकगुणाकाङ्क्षा, अतः तादृश आकाङ्क्षायां सत्यं तत् शामकज्ञानं भवति, अभेदविषयकमानसबोधः। तद्विषयत्वम् अभेदस्य अस्ति इति कृत्वा तस्य वेदतात्पर्यविषयत्वं वक्तुं शक्यते इत्येवम्। एतदेव विषदयति इमामगृह्णन् अक्षतमेव इत्यन्तेन ग्रन्थेन इति। मन्त्र अश्वाभिधानी इति मन्त्रस्य अश्वरशनाग्रहणे अङ्गत्वम् इत्येतावन्मात्रस्यैव विषयीकरणादित्यर्थः। तत्र मूले मन्त्र अश्वाभिधानी सम्बन्धमात्रस्यैव इत्यस्ति, तदत्र उच्यते। मन्त्रस्य अश्वरशनाग्रहणे अङ्गत्वम् इत्येतावन्मात्रस्यैव विषयीकरणात् विधिना तस्य मन्त्रस्य अश्वाभिधान्यङ्गत्वस्य तस्य च लिङ्गकल्प्यश्रुत्यैव इति। तस्य नाम मन्त्रस्य अश्वाभिधान्यङ्गत्वस्य लिङ्गकल्प्यश्रुत्यैव अयमंशः सन्ति। लिङ्गकल्प्यश्रुतिः इति रशनेत्यर्थप्रकाशनसामर्थ्यरूपलिङ्गेन कल्प्यया
इमामगृभ्रन् इति मन्त्रेण रशनां गृह्णीयादिति श्रुत्या इति। लिङ्गकल्पे श्रुतिः नाम कीदृशी भवति इति चेत् एवं भवति। इमामगृभ्रन् इति मन्त्रेण रशनां गृह्णीयादिति श्रुत्या। एतादृशश्रुतिः वयम् अंशो लभ्यते इति सिद्धौ इति। कल्पितश्रुत्या गर्दभरशनाग्रहणे अशुरशनाग्रहणे च उभयत्रापि मन्त्रसम्बन्धावगत्य अशुरशनासम्बन्धस्यापि मन्त्रस्य सिद्धौ इत्येवम्। कल्पिताया श्रुतिः लिङ्गेन कल्पिताया श्रुतिः तया श्रुत्या गर्दभरशन अशुरशन साधारण्येन यद् ग्रहणं वर्तते उभयसम्बन्धि ग्रहणं यद्वर्तते तत्र अयं मन्त्रः प्राप्नोति। तत्र उभयत्रापि मन्त्रसम्बन्धः अवगतः तर्हि अशुरशनासम्बन्धस्यापि मन्त्रस्य सिद्धः एव अर्थे इत्येवं सम्बन्धोऽपि सिद्धः इति। एतद्वाक्य वैयर्थ्यपरिहारार्थमिति मूले अस्ति। एतद्वाक्य आपत्तेः इत्यस्ति। एतद्वाक्यं नाम इत्येषाभिधानी मादत्ते इति वाक्यम्। इति ब्राह्मणवाक्ये इत्यर्थः। तत्परिहारार्थं तादृशवैयर्थ्यपरिहारार्थं तद्वाक्यवैयर्थ्यपरिहाराय वेदतात्पर्यविषयत्व अनापत्तेः त्वदुक्तरीत्या कल्पितश्रुत्यभावस्य वेदस्थपदवृत्त्यविषयत्वात् वेदजन्यशाब्दबोध अविषयत्वाच्च तत्त्वानापत्तेः इत्यर्थः। अयं यः अनुमीयमानः श्रुत्यभावः सः वेदतात्पर्यविषयीभूतो न स्यात्। किमर्थं? भवदीयपरिष्कारः कीदृशः? वेदस्थपदवृत्तिविषयत्वं वा वेदजन्यशाब्दबोधविषयत्वं वा तदुभयमपि अत्र नास्ति। पदवृत्तिविषयत्वमपि नास्ति, शाब्दबोधविषयत्वमपि अनुमीयमानश्रुत्यभावस्य नास्ति इत्येवम् अत्र न स्यात्। ननु इष्टापत्तिरेव इत्यतः परिसङ्ख्याफलकत्वं नापत्। अस्तु मास्तु, लिङ्गकल्पे श्रुत्यभावः अनुमीयते, तस्य अनुमीयमानस्य श्रुत्यभावस्य तात्पर्यविषयत्वं न स्यात्। मास्तु इति वक्तुं न शक्यते। तो हि परिसङ्ख्याफलकत्वेन अस्य विधेः सार्थक्यं वक्तव्यं तदिदानीं न उपपादितं स्यादित्येवम्। गर्दभरशनारूपशेषिनिवृत्तिरूपपरिसङ्ख्याफल रूपफल अनिर्वाहः दोषः इति भावः। गर्दभरशनारूपशेषिनिवृत्तिरूप गर्दभरशनारूप या शेषिणी तस्याः निवृत्तिरूपा या परिसङ्ख्या तद्रूपं यत् फलं तस्य निर्वाहो न स्यादित्येवं भावः। स्वसिद्धान्तं निगमयति अतश्चेति। निरुक्तनियमे दोषसद्भावात् अतः नाम निरुक्तनियमे दोषः वर्तते इति। तच्च तादृशवेदतात्पर्य अविषयत्वञ्च अविषयत्वं न तच्च गुणविशिष्टद्रव्यस्य एकहायन्य तादृश वेदतात्पर्यविषयत्वमित्येवम् अपेक्षते। अविषयत्वमिति जातं। वेदतात्पर्यविषयत्वञ्च अभेदेपि मानस अभेदेपि अभेदो नाम मानसबोधे विषयीभूतः यः अभेदः इत्येवम्। अभेदेप्यक्षतमेव अक्षतमेवेति अतः नीलो घटः इत्यादौ अभेदभानं मानसमिति मदुक्तं युक्तम् इत्येवम् अभिप्रायः अस्ति। नैयायिकमतेऽपि स्थलविशेषे अभेदस्य मानसबोधविषयत्वसमर्थनं। नैयायिकैः अपि स्थलविशेषे अभेदः मानसबोधविषयः इति स्वीक्रियते, तदुपपाद्यते। आवश्यकञ्च एतत् परेषामपि आवश्यकं नाम किम् इति चेत् मानसबोधे अभेदः भासते इति परेषामपि आवश्यकम्। एवं रीत्यनुसरणं परेषामपि आवश्यकं स्थलविशेषे। क्व इति चेत् तदुच्यते इष्टसामान्यसाधनत्वस्यैव लिङ्गर्थत्वात् स्वर्गादिपदार्थस्य च कामनाविशेषणत्वेन इष्टे अभेदान्वय अनुपपत्तेः इष्टसाधनीभूतयागानुकूलकृतिमान् स्वर्गकामः इति शाब्दबोधस्य आवश्यकत्वात् तदुत्तरम् इष्टे स्वर्ग अभेदबोधः मानसः एव शास्त्रतात्पर्यविषयः इति परेषामपि एवम् अङ्गीकर्तव्यं भवति। परैः अप्येवम् अङ्गीकर्तव्यम्। तत्र लिङ्गर्थः कः इति चेत् इष्टसामान्यसाधनत्वम् इष्टसाधनत्वं कृतसाध्यत्वं बलवदनिष्ठ अनुबन्धित्वम् इत्येवं त्रितयमस्ति। तत्र एकः अंशः गृहीतः इष्टसामान्यसाधनत्वम् इत्येवं। तत्र सामान्यशब्दः किमर्थं निवेशितः इति चेत् विशेषः
विधिप्रत्ययेन शक्तिवृत्त्या न बुध्यते इष्टसाधनत्वमेव तत्र इष्टसामान्यं बुध्यते विशेषः न बुध्यते इति वक्तुं सामान्यशब्दः तत्र निवेशितः अस्ति इष्टसाधनत्वमित्येव अर्थः विशेष अवधारणमत्र न भवति शक्त्या विशेषावधारणं न भवति इति द्योतनार्थं सामान्यशब्दः निवेशितः अतः इष्टसामान्यसाधनत्वमित्येव लिङ्गर्थः इष्टविशेषसाधनत्वं लिङ्गर्थो न नाम स्वर्गसाधनत्वम् इति लिङ्गर्थो न इष्टसाधनत्वमित्येव लिङ्गर्थः वर्तते इत्येवम् इदानीं स्वर्ग इष्टः वस्तुतः कः भवति स्वर्गः एव भवति परन्तु स्वर्गशब्दः को वर्तते इष्टस्य स्वर्गेण सह भेदः वक्तुं न शक्यते स्वर्गः स्य इष्टेन सह भेद स्वर्गाभिन्नं यदिष्टं तत् साधनत्वम् इत्यपि वक्तुं न शक्यते किमर्थं स्वर्गादिपदार्थस्य च कामनाविशेषणत्वेन इष्टे अभेदान्वय अनुपपत्तेः विधिना इष्टविशेषसाधनत्वं न बुध्यते इष्टसामान्यसाधनत्वेव शक्तिः तत्र इष्टं किम् इष्टविशेषाकाङ्क्षा सामान्यस्य विशेषाकाङ्क्षानां सत्यं स्वर्गः इत्येव अङ्गीकार्यं तर्हि इष्टविशेषः कः स्वर्गः इति वक्तव्यं तर्हि अत्र शाब्दबोधे एव अभेदः स्वर्गस्य इष्टस्य च मध्ये शाब्दबोधे अभेदः भासते एव इति चेत् तदपि वक्तुं न शक्यते यतोहि स्वर्गादिपदार्थाः ये वर्तन्ते नाम तत्र आदिशब्देन यत् किञ्च स्वर्गकामः पशुकामः पुत्रकामः इत्यत्र पुत्रपश्वादिनः ये वर्तन्ते तेषां कामनाविशेषणत्वेन भानमस्ति इतरविशेषणत्वेन अन्वितस्य पदार्थान्तरविशेषणत्वं वक्तुं न शक्यते तर्हि कामनाविशेषणीभूतस्वर्गः स्वर्गकामः इत्यत्र स्वर्गविषयककामनावान् एवम् अयं मुख्यविशेष्यः वर्तते नैयायिकमते तर्हि स्वर्गविषयककामनावान् इत्यत्र विषयतासम्बन्धेन स्वर्गः कामनायां विशेषणमस्ति तर्हि कामनाविशेषणत्वेन भासमानस्वर्गः कथम् इष्टे अभेदेन अन्वयितुं प्रभवति अन्यत्र अन्वितस्य अन्यत्र पुनः अन्वयान्तरं वक्तुं न शक्यते अतः इष्टे अभेदान्वय अनुपपत्तेः नाम शक्त्या इष्टविशेषो न गम्यते अन्वयद्वारा वक्तुं शक्यते इष्ट स्वर्गाभिन्नः इष्टः इति वक्तुं शक्यते चेत् तदपि न सम्भवति स्वर्गशब्दस्य अन्यत्र अन्वयः क्लुप्तः अस्ति अतः इष्टेन सह अभेदान्वयः वक्तुं न शक्यते तर्हि इष्टसाधनीभूतयागानुकूलकृतिमान् स्वर्गकामः इत्येव शाब्दबोधः वक्तव्यः स्वर्गसाधनीभूतयागानुकूलकृतिमान् स्वर्गकामः इति तु नैव भवति अतः इष्टसाधनीभूतमित्येव वक्तव्यं शाब्दबोधकाले इति शाब्दबोधस्य आवश्यकत्वात् इत्येव अङ्गीकार्यं तत्र इष्टस्य स्वर्गेण सह अभेदः शब्दमर्यादया न बुध्यते इति परन्तु तदुत्तरं तादृशशाब्दबोधादनन्तरम् इष्टे स्वर्ग अभेदबोधः मानसः एव शास्त्रतात्पर्यविषयः इति तैः अपि एवं स्वीक्रियते तदुत्तरं शाब्दबोधोत्तरकाले स्वर्ग अभेदबोधः मानसः इष्टेन सह स्वर्गस्य अभेदबोधः सः मानसः इत्येव ग्राह्यं यतोहि तत्र शाब्दबोधमर्यादाम् उल्लङ्घ्य एकत्र अन्वितस्य स्वर्गस्य अन्यत्र अन्वयः स्वीकर्तुं न शक्यते अतः शाब्दबोधे इष्टस्वर्गयोः अभेदबोधः नैव सम्भाव्यते तस्मात् मानसबोधविषयत्वमेव अभेदस्य स्वीकार्यम् इत्येवम् इति तावन्मात्रं न एतादृशतात्पर्यविषयीभूतः भूतबोधः एव च इष्टे स्वर्गभेदनिश्चयप्रतिबध्यः न तु शाब्दबोधः इति त्वयाप्यङ्गीकार्यम् इति न ममैव तच्चोद्यावकाशः तादृश मानस अभेदः मानसबोधविषयः इत्येतावन्मात्रं न तदस्ति एव अन्यदपि इष्टे स्वर्गभेदनिश्चयप्रतिबध्यः कः इष्टः न स्वर्गः इत्येवं निश्चयः वर्तते प्रतिबन्धकनिश्चयः वर्तते तत् प्रतिबध्यः कः शाब्दबोधः प्रतिबद्धो वा इति चेत् शाब्दबोधो न प्रतिबद्धः किमर्थं समानविषयकत्वं नास्ति तत्र इष्टः न स्वर्गः इत्यदि उच्यते स्वर्गत्वाभाववान् इत्यदि उच्यते तर्हि इष्टे स्वर्गभेदः तत्र प्रतिबन्धकज्ञाने विषयः तर्हि तत्र प्रतिबद्धज्ञानं किं वक्तव्यम् इष्टः स्वर्गः इति वक्तव्यं तत्काले एव तद् भेदः प्रतिबन्धक समानाकारकत्वं तत्काले एव वक्तुं शक्यते परन्तु शाब्दबोधे
इष्टः स्वर्गः इति बोधः नैव तत्र इत्यंशः नैव भासते। इष्टसाधनीभूतजागानुकूलकृतिमान् स्वर्गकामः इत्यत्र स्वर्गस्य इष्टस्य च सम्बन्धः एव तत्र नास्ति, अभेदादिसम्बन्धः एव नास्ति। अतः इष्टः न स्वर्गः, इष्टः स्वर्गभेदवान् इति वा। तादृशनिश्चयस्य प्रतिबन्धकनिश्चयस्य प्रतिबध्यः शाब्दबोधः न भवति, अपि तु मानसबोधः एव। एतादृशतात्पर्यविषयीभूतबोधः एव, एतादृशतात्पर्यविषयीभूतो नाम तादृशवेदापेक्षशामकज्ञानविषयीभूतः यः बोधः प्रकृतिमानसबोधः, तादृशमानसबोधः एव तत्र कः भवति, इष्टे स्वर्गभेदनिश्चयस्य प्रतिबन्धकनिश्चयस्य प्रतिबद्ध्यो भवति। यदि पूर्वम् इष्टे स्वर्गभेदनिश्चयः अस्ति चेत् तत्र तादृशबोधो न भवति। तथा अत्र किं वक्तव्यं, मरणकामो यजेत इत्येवं किञ्चिदस्ति। यस्य रोगातिशयः वर्तते, रोगातिशयेन एतेन मरण कामो यजेत इत्येवं वाक्यं वर्तते, तत्र अन्ते आयाति। तत्र मरणकामो यजेत इत्यत्र सामान्यतः यस्य रोगातिशयः वर्तते तेन अयं यागः कर्तव्यः इत्येवं। मरणकामो यजेत, तर्हि मरणं फलम्, इष्टं न मरणमिति तत्र निश्चयः अस्ति। इष्टं मरणं नास्ति, इष्टं न मरणमिति निश्चयः अस्ति। मरणं नेष्टं, परन्तु तद्विना प्रयोजनान्तरं किञ्चित् नास्ति इत्येवं स्थितिः। इष्टं न मरणमिति निश्चयः अस्ति। तत्काले मरणकामो यजेत इति शाब्दबोधः प्रतिबध्यते वा इति चेत् न प्रतिबध्यते। मरणकामः इत्यस्य मरणविषयककामनावान् इत्येवं तावदेव भवति। अतः तत्र अयं निश्चयः तदंशे प्रतिबन्धकः न भवति। शाब्दबोधं प्रति अयं निश्चयः प्रतिबन्धको न भवति, अपि तु शाब्दबोधात् उत्तरकाले जायमानः यः मानसबोधः, इष्टः मरणम्, इष्टं मरणम् इति यः मानसबोधः, तस्य प्रतिबन्धः अनेन क्रियते इत्येवम्। अतः यदि एतादृशप्रतिबन्धकनिश्चयः वर्तते, इष्टः स्वर्गभिन्नः इत्येवं, तर्हि तत् प्रतिबद्धः शाब्दबोधो न भवति, अपि तु मानसबोधः एव भवति इत्यवश्यम् अङ्गीकार्यं। न तु शाब्दबोधः इति त्वयाप्यङ्गीकार्यमिति न ममैव तच्चोद्यावकाशः। तर्हि भवतापि क्वचित् स्थलविशेषे किं स्वीकार्यम्, अभेदः मानसबोधविषयः इत्यवश्यम् अङ्गीकार्यं। प्रतिबद्धप्रतिबन्धकभावोऽपि मानसबोधमादायैव वक्तव्यं, शाब्दबोधमादाय प्रतिबद्धप्रतिबन्धकभावः भवतापि वक्तुं न शक्यते। तत्र मन्मते कथं दोषारोपः क्रियते। अतः मानसबोधविषयस्यापि वेदतात्पर्यविषयत्वम् अङ्गीकर्तुं शक्यते, यदि तादृशमानसबोधविषयः वेदापेक्षशामकज्ञानविषयः वर्तते चेत्। इत्येवम् अंशः अत्र द्योतितः अस्ति। तदीय व्याख्यानं, ननु नीलोघटः इत्यादौ अरुणवाक्ये च समानाधिकरणनामार्थयोः अभेदेनान्वयः इति व्युत्पत्त्याश्रयणेन अभेदस्य शाब्दत्वमेव नैयायिकमते इव किन्न स्वीक्रियते इत्यतः आवश्यकं चेतदिति। नीलोघटः इत्यादौ यथा अभेदः तत्र समानाधिकरणनामार्थयोरभेदेनान्वयः, नामार्थयोः द्वयोः नामार्थयोः इति सामानाधिकरण्यं वर्तते, तर्हि अभेदेनान्वयः इति सामान्यतः व्युत्पत्तिरस्ति। नीलोघटः इत्यादौ अभेदः स्वीक्रियते। तद्वत् अरुणवाक्येऽपि भवतु, अरुणया पिङ्गाक्षेकः यन्या सोमं क्रीणाति इत्यत्रापि अभेदः विषयो भवतु, समानाधिकरणनामार्थाः वर्तन्ते, अरुणया पिङ्गाक्षे एकः यन्य इति। अतः परस्परम् अभेदः तत्र विषयः भवतु, शाब्दबोधे एव विषयः भवतु। अतः अभेदस्य शाब्दत्वमेव स्वीक्रियताम् इति प्रश्नः तत्र उच्यते। इदं परैः अपि तथा स्वीकर्तुं न शक्यते, स्थलविशेषे तैः अपि अन्यथा स्वीकरणं क्रियते इति। अवश्यकञ्च एतत् परेषामपि, एतत् नाम अभेदस्य मानसबोधविषयत्वाश्रयणेन समर्थनं परेषामप्यस्ति। अभेदः मानसबोधे विषयो भवति इति परैः अपि क्वचित् स्थलविशेषे स्वीक्रियते, परेषामपि नैयायिकानामपि। इष्टसामान्येति यजेतस्वर्गकामः इत्यादौ नैयायिकमते स्वर्गसाधनत्वं न लिङ्गर्थः, अपि इष्टसामान्यसाधनत्वमेव। इष्टविशेषसाधनत्वं लिङ्गर्थः इति उच्यते, तर्हि पुनः व्यभिचारः स्यात्। उद्भिदा यजेत पशुकामः, यजेतस्वर्गकामः इत्यत्र पुनः तत्र इष्टविशेषो भिद्यते, पुनः शक्तिनेकत्वं स्यात्। अतः तत्र इष्टसामान्यसाधनत्वमित्येव लिङ्गर्थः, विशेषसाधनत्वं न। तस्य धात्वर्थे यागे अन्वयः, इष्टसामान्यसाधनत्वं धात्वर्थेऽन्वेति,
तस्य च आख्यातार्थकृतो धात्वर्थः कृतो वन्वेति तस्याश्च अन्य अविशेषणीभूतप्रथमान्तपदोपस्थाप्य अन्वये तस्याः नाम कृतेः कृतेः प्रथमान्तपदोपस्थाप्य स्वर्गकामे अन्वयः वर्तते इत्येवं तथा च इष्टसाधनीभूतयागानुकूलकृतिमान् स्वर्गकामः इति तन्मते शाब्दबोधः एवं च स्पष्टः एव तत्र च इष्टे स्वर्ग अभेदः न भासते इष्टे स्वर्गाभेदः अभेदभानं शाब्दबोधे न भवति इत्येवं ननु स्वर्गपदोपादानात् तत्र इष्टाभेदसिद्धिः अतः स्वर्गपदार्थस्य स्वर्गपदमपि अस्ति स्वर्गकामः इत्यत्र स्वर्गशब्दोऽप्यस्ति तस्मात् तत्र इष्टेन सह अभेदसम्बन्धः वक्तुं शक्यते किल इति चेत् तत्र उच्यते स्वर्गपदार्थस्य च कामनाविशेषणत्वेन इष्टे अभेदान्वये अनुपपत्तेः इति दूषणं न परिहारः उक्तः कामनाविशेषणत्वेन इति स्वर्गकामपदात् स्वर्गविषयककामनावान् इति बोधेन कामनायां स्वर्गस्य विशेषणत्वेन आख्यातार्थे इष्टे अभेदान्वय अनुपपत्तिः इत्यर्थः अन्यत्र विशेषणीभूतमस्ति स्वर्गकामः इति शब्दः तत्र उपपदसमासः वर्तते स्वर्गं कामयते इति स्वर्गकामः अतः स्वर्गविषयककामनावान् इति तत्र बोधो भवति कामनायां स्वर्गः विशेषणत्वेन विषयतासम्बन्धेन अन्वितः अस्ति तर्हि आख्यातार्थे इष्टे आख्यातार्थो नाम विध्यर्थे इष्टे भेदेन अन्वयः वक्तुं न शक्यते अन्यत्र अन्वितत्वात् इत्येवम् एकमते प्राथमिकशाब्दबोधं दर्शयति इष्टसाधनीभूतमित्यादि तदुत्तरं नाम प्राथमिकशाब्दबोधादनन्तरं तैः अपि तथैव स्वीकार्यं तदुत्तरम् इष्टे स्वर्गाभेदबोधः मानसः एव इत्येवम् अङ्गीकार्यम् तन्मते उपपत्तिः स्वप्रदर्शितरीत्यैव उपपादनीया इत्याह इष्टे स्वर्गाभेदबोधः मानसः एव यथा मीमांसकानाम् अभेदबोधः मानसः तद्वत् स्थलविशेषे नैयायिकैरप्येवमेव स्वीकार्यम् अन्या गतिर्नास्ति अन्यथा तैः निरूपणं क्रियते शाब्दमर्यादा त्यक्ता स्यात् इत्येवम् एवं यागे स्वर्गसाधनतापि न प्राथमिकशाब्दबोधविषयः किन्तु मानसी एव इत्यपि बोध्यम् स्वर्गसाधनता मानसी नाम मानसबोधविषयः इत्येवम् किमर्थं शाब्दबोधे तु इष्टसाधनत्वाश्रयः धात्वर्थ इत्येव अवगम्यते स्वर्गसाधनताश्रयः धात्वर्थ इति तु नावगम्यते इष्टे स्वर्गाभेदबोधः मानसश्चेत् स्वर्गसाधनताबोधः यागेऽपि मानसः एव भवति सः शाब्दबोधविषयो न भवति इति शब्दस्तदावश्यकता प्रदर्शनसमाप्तिसूचकः आवश्यकञ्च इत्येवम् उक्त्वा शब्दतात्पर्यविषयः इति एतावत्पर्यन्तं भवद्भिरपि अवश्यतया अङ्गीकार्यमेव इत्येवम् एवञ्च मानसबोधस्यापि तात्पर्यविषयत्वात् इष्टस्वर्ग अभेदः यागे स्वर्गसाधनत्वञ्च भवन्मते सिद्ध्यति नान्यथा इति मानसबोधस्यापि तात्पर्यविषयत्वं स्वीकृत्यैव इदम् अंशद्वयं भवता वक्तव्यम् अंशद्वयं किमिति चेत् इष्टस्य स्वर्गेण सह अभेदः यागे स्वर्गसाधनत्वबोधः यतोहि इष्टसाधनत्वं यागे अन्वितं चेदपि स्वर्गसाधनत्वं नान्वितम् इति कृत्वा अतः अयं सर्वोऽपि मानसबोधविषयः इत्यवश्यम् अङ्गीकार्यं भवता स्थलविशेषे इति भावः तावन्मात्रं न प्रतिबद्धप्रतिबन्धकभावोऽपि मुदुक्तरीतिमाश्रित्यैव त्वयाप्युपपादनीयः इत्याह एतादृशेति शाब्दबोधोत्तरं जायमानः मानसः इष्टस्वर्गाभेदबोधः एव एतादृशतात्पर्यविषयीभूतबोध एतादृशं नाम शाब्दबोधोत्तरकालिकः यः मानसः बोधः सः इति स्वर्गभेदेति इष्टं न स्वर्गः इति भेदनिश्चयस्य प्रतिबध्यः इत्यर्थः इष्टं न स्वर्गः इति कदाचित् भेदनिश्चयः वर्तते तत्काले न शाब्दबोधः इति तत्र इष्टे स्वर्गाभेदस्य अभानादिति भावः कदा प्रतिबद्धप्रतिबन्धकभावो भवति समानाकारकत्वमस्ति चेत् प्रकृते समानाकारकत्वं नास्ति इति कृत्वा शाब्दबोधः प्रतिबद्धो न भवति शाब्दबोधोत्तरकालिकः मानसबोधः एव प्रतिबद्धो भवति इत्येवं शाब्दबोधस्य प्रतिबन्धः इष्टं न स्वर्गः इति प्रतिबन्धकेन निश्चयेन कर्तुं न शक्यते समानविषयकत्वं नास्ति इति कृत्वा अतः त्वयापि नाम नीलोघटः इत्यादावभेदः शाब्दः इति वदता नैयायिकेन भवतापि अयम् अंशः स्वीकार्यः अतः न ममैव तच्चोद्यावकाशः मम नीलोघटः इत्यादौ अभेदानुभवः मानसबोधमादायेति वादिनः मीमांसकस्य मम अयं चोद्यावकाशो नास्ति एतच्चोद्यावकाशः न न च उभयाश्रयं दोषः एकश्चोद्यो विचारयन् इति न्यायात् यत्र उभयोर्मते
दोषः वर्तते दोषः यद्युभयाश्रयः नाम उभयाश्रितः उभयोर्मते दोषः वर्तते तं दोषम् एकः अविचारयन् न चोद्यः विचारमकृत्वा तस्य उद्भावनं न कर्तव्यम् इत्येवम् उभयोर्मते यः समानः दोषः वर्तते अविचार्य तस्य उद्भावनं न कर्तव्यं तर्हि अत्र अभेदः मानसः अरुणैकहायनीस्थले अभेदः मानसः इत्युच्यते चेत् भवतां पक्षे पेयं श्रमः अस्ति अतः अत्र दोषापादनं कर्तुं न शक्यते इत्यंशः अत्र निरूपितः अस्ति